नमामि श्री वेंकटेशं सर्वानिष्टनिवारकं सर्वाभीष्टप्रदं शेषं रामार्याभीष्टदैवतं यत्कृपा कारुण्यबलात् श्रीमध्वशास्त्रं भाति मया अस्तु एषा भक्तियुक्ता रामाचार्य गुरुपादयोः सेवा। नमो भगवते तस्मै सर्वतः परमायते सर्वप्राणिहृदिस्थाय वामनाय नमो नमः। पूर्वतन उपन्यासे मुक्तनियामक भगवतो महिमा वर्णनं तथा भगवल्लोकप्राप्तं ज्ञानिनः फलप्रकारं ज्ञातवन्तः स्म। अथ प्रथमाध्यायस्य द्वितीयावल्यां 20 मन्त्रः। अयं मन्त्रः मुक्तनियामक भगवतो ऐश्वर्यादि सामर्थ्यम् उपदिशति। अयं मन्त्रः 45 अक्षराण्योपेत भूरित्रिष्टुपछन्दोबद्धः। श्रुतिमन्त्रः अस्ति अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायां तमक्रतुः पश्यति वीतशोको धातुः प्रसादात् महिमानमात्मनः। एवं उपदिश्यमान ब्रह्मज्ञानिनः फलम् उक्त्वा मुक्तनियामक भगवन्तम् उपदिशति वेदपुरुषः अणोरणीयान् इति। अणोरणीयान् महतो महीयान् आत्मा। आत्मा भगवान् अणोरणीयान् सूक्ष्मादपि सूक्ष्मतरः महतो महीयान् स्थूलादपि स्थूलतरः स्थूलस्यैव अणुः प्रतियोगित्वात् अणोरणीयस्त्वम् एव लेशेन दर्शयति। अणोरणीयान् महतो महीयान् आत्मा। अस्य जन्तोर्निहितो गुहायाम् एवं न बभूव इत्यादिना उक्तदिशा अस्य अनादिनित्यस्य जन्तोः जीवस्य गुहायां हृदि प्रेरकतया निहितः नितरां स्थितः इति। अत्र इयं शंका उद्भाव्यते अणोरणीयान् इति मन्त्रः जीवपर एव खलु। हन्ताञ्चेन्मन्यते हन्तुम् इति पूर्वमन्त्रे जीवस्यैव प्रकृतत्वात्। अन्यथा मध्ये जीवनित्यत्वकथनस्य असंगतत्वात् इति चेत् अतः तस्य उपयोगं दर्शयन् अस्य जन्तोर्निहितो गुहायाम् इति श्रुतिवाक्यं भाष्ये व्याचष्टे। एवं नित्यस्य जन्तोः गुहायां निहितः इति। तथा च परमात्मनः नित्यभूत जीव हृद्गतत्वं वक्तुं
जीवस्य नित्यत्वम् उक्तम् इति न असंगतिः इति भावः। किंच न च जीवस्य अणोरणीयत्वं महतो महीयत्वं वा युज्यते तस्य अणुत्वात् न च अणुमहत्वा यत्लोके अस्ति तत् आत्मकत्वेन तथा व्यवहारः तर्हि अणुर्महान् इत्येव वक्तव्यत्व आपातात्। अतो अणोरणीयान् महतो महीयान् इति अणुमहत् भिन्नत्वस्यैव अवगमाच्च। तमक्रतुः तम अक्रतुः। भाष्ये अक्रतुः क्रतु उपलक्षित कर्मरहितः तम पश्यति इति प्रतीति निवारयन् व्याचष्टे ए विष्णौ क्रतुः यस्य सः अक्रतुः तन्निश्चयः इति। अ इत्यस्य सप्तमी ए इति। अ शब्दो ब्रह्मवाची। अ इति ब्रह्म इति श्रुतेः। अक्रतुः अकारवाच्य परमात्मा विषये क्रतुः निश्चयो यस्य सः अक्रतुः इत्यर्थः। तर्हि विष्णु विषय क्रतुमान् पश्यति कथम्? क्रतोः कर्मात्मकत्वेन तस्य साक्षात् अपरोक्ष साधनत्व अभावात् इति चेत् अतः भाष्ये आह तत् निश्चयः इति। श्रवणादिरूप निश्चय एव क्रतुशब्दार्थः। अक्रतुः तम् महिमानमात्मनः आत्मनः स्वस्य महिमानं माहात्म्यः इति अन्यथा प्रतीति निरासाय भाष्ये महिमानमात्मनः इत्येतद्व्याचष्टे आत्मनः सकाशात् महिमानं महामानम् इति। आत्मनो जीवात् महिमानं महत् मानं गुणपरिमाणं यस्य सः महिमानस्तं परमात्मानम् इति भावः। महिमानं मान इति धातोः महि महत् मानं यस्य सः महिमा इति तं महिमानम् इत्यर्थः। सकल जीवेभ्योऽपि उत्तमत्वेन एव अपरोक्ष ज्ञानम् न तु ऐक्येन इत्यर्थ सूचनाय इदं विशेषणम् इति ज्ञातव्यम्। अतो इतः पर्यन्तम् श्रुतिवाक्यस्य अर्थम् इदं स्यात् तम् अणीयस्त्वादि उक्त गुणयुक्तम् आत्मनः स्वस्मात् महिमानं महान्तं महागुणपरिमाणम् अक्रतुः अकारवाच्य विष्णुविषयक क्रतुशब्दित श्रवणादिरूपेण निश्चयवान् अधिकारी पश्यति धातुः प्रसादात्
वीतशोकः भवति। धातु प्रसादात् हरे प्रसादात् पश्यति ध्यानद्वारा साक्षात् करोति ततश्च वीतशोको भवति। उक्तम अर्थम दृढीकुर्वन् आत्मनो जीवात् कस्मात् महिमा इत्युक्तम् इति निश्चायक स्मृति प्रमाणं भाष्ये दर्शयति। जीवाद् गुणपरिमाणं यस्माद् विष्णोर्महत्तरं तस्मात् जीवात् स महिमा विष्णुः इत्युच्यते श्रुतौ इति च। अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायां तमक्रतुः पश्यति वीतशोको धातुः प्रसादात् महिमानमात्मनः। अथ प्रथमाध्यायस्य द्वितीयावल्याम् 21 मन्त्रः। अयं मन्त्रः अपि मुक्तनियामक भगवतो ऐश्वर्यादिमहिमानं प्रतिपादयति। अयं मन्त्रः 32 अक्षराण्योपेत अनुष्टुपछन्दोबद्धः। श्रुतिमन्त्रः अस्ति आसीनो दूरं व्रजति शयानो याति सर्वतः कस्तं मदामदं देवं मदन्यो ज्ञातुमर्हति। आसीनो दूरं व्रजति। आसीनः उपविष्टः एव दूरं व्रजति। शयानो याति सर्वतः। शयान एव सर्वतो याति। आसीनस्य दूरव्रजनादिकं विरुद्धं न हि भगवान् मायावी येन ऐन्द्रजालिकक्रिया अक्रियावत् उपपत्तिः स्यात् इत्यत आह भाष्ये ऐश्वर्याद् एव आसीनो दूरं व्रजति इत्यादि इति युज्यते इति शेषः। परमैश्वर्यात् इति यावत् आसीनस्य दूरव्रजनं व्याहतेः इत्युक्तं घटकम् उक्तम्। ऐश्वर्याद् एव आसीनो दूरं व्रजति इत्यादि इति। तत् कुतः इत्यतः भाष्ये तत् स्मृति प्रमाणं दर्शयति। आसीनो दूरं व्रजति शयानो याति सर्वतः ऐश्वर्याद् भगवान् विष्णुः विरुद्धं कटयत्यसौ इति च। कस्तं मदामदं देवं मदन्यो ज्ञातुमर्हति। तं मदामदं मदः सुखः अमदो दुःखं मदसहितः अमदः येन असौ मदामदः तं मदामदं तं विबुधासुर सुखदुःखकारणम् इति यावत्। देवं भगवन्तं मदन्यः को वा मद्वत् सकल वेदोक्त प्रकारेण ज्ञातुम् अर्हति न कः अपि इत्यर्थः इति यमवचनम्।
आसीनो दूरं व्रजति शयानो याति सर्वतः कस्तं मदामदं देवं मदन्यो ज्ञातुमर्हति। अथ प्रथमाध्यायस्य द्वितीयावल्यां 22 मन्त्रः। अयं मन्त्रः ऐश्वर्यादिमहिमोक्तपूर्वकं तद्भगवज्ञानिनः फलं प्रतिपादयति। अयं मन्त्रः 31 अक्षराण्योपेत निश्रुत अनुष्टुपछन्दोबद्धः। श्रुतिमन्त्रः अस्ति अशरीरं शरीरेषु अनवस्थेषु अवस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। अशरीरं शरीरेषु अनवस्थेषु अवस्थितम् अनवस्थेषु शरीरेषु अशरीरम् अवस्थितम् अनवस्थेषु नश्वरेषु शरीरेषु प्राणिदेहेषु अनवस्थेषु शरीरेषु अशरीरं तत् शरीरनिमित्तक विकाररहिततया अवस्थितम् अशरीरम् अवस्थितम् महान्तं विभुम् आत्मानं महान्तं देशकालगुणो महान्तं विभुं समर्थं आत्मानं स्वामिनं मत्वा ज्ञात्वा धीरः अपरोक्षज्ञानी न शोचति मुक्तो भवति इति। अशरीरं शरीरेषु अनवस्थेषु अवस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। इदानीम् अत्र एव विरमामि। उर्वरितविषयम् अग्रे अनुकरिष्यामः। श्रीकृष्णार्पणमस्तु।